उद्यमेन ही सिद्ध्यन्ति कार्याणि। एकस्मिन् ग्रामे हरिः रविः चरणान्नुः द्वे मित्रे अवसताम्। द्वयोः मित्रयोः हरिः परिश्रमी कर्मठः, परं रविः अलसः अविवेकी च आसीत्। रविः कदापि किमपि कार्यं न अकरोत्, परं हरिः परिश्रमेण निज परिवारं पालयति स्म। एकदा हरिः गोधूमस्य शस्यम् उत्पादयितुं वाञ्छति स्म। सः रवेः समीपं गत्वा अवदत्, भो मित्र, कृषिकार्याय एषः उचितः समयः अस्ति, आगच्छ, निजक्षेत्रं कर्षाव। रविः दुःखी भूत्वा अवदत्, अरे किं न पश्यसि, अहं ज्वरेण ग्रस्तः अस्मि, कृपया मम क्षेत्रम् अपि कर्ष। हरिः अजानात् यत् रविः सत्यं न वदति, तथापि सः तस्य क्षेत्रम् अपि अकर्षत्। अन्यस्मिन् अहनि मार्गे रविं दृष्ट्वा हरिः तम् अवदत्, मित्र, मया सह चल, आवाम क्षेत्रे गोधूमस्य बीजानि वपाव। रविः आलस्येन अवदत्, त्वं चल, अहम् आगच्छामि। हरिः एकाक्येव अगच्छत्। रविः गृहं गत्वा अस्वपत्। कतिपयेभ्यः दिनेभ्यः अनन्तरं हरिः पुनः रविम् अवदत्, रवे, अहं तव क्षेत्रे बीजानि अवपम्, मया सह चल, क्षेत्राणि जलेन सिंचाव। रविः प्रत्यवदत्, अधुना तु अहं विश्रामं करोमि, त्वं चल, विश्रामं कृत्वा अहं अवश्यमेव आगमिष्यामि। एवं हरिः तस्य क्षेत्रं जलेन असिंचत्। कालांतरं शस्यं कर्तितुं समयः आगच्छत्। उद्यमी हरिः मित्रस्य समीपं गत्वा अवदत्, हे रवे, त्वं मम मित्रमसि इत्यर्थं वदामि, मा प्रमद, पक्वं शस्यं कर्तितुं समयः एष, यदि अद्य त्वं क्षेत्रं न गच्छति, तहिर्श्वः वृष्टि तव शस्यं नाशयिष्यति। अकर्मण्यः रविः मूर्खः अपि आसीत्, सः हरिणा सह न अगच्छत्। हरिः स्वशस्यं कर्तित्वा गृहम् आनयत्, सुरक्षिते स्थाने च व्यवस्थापयत्। अन्यदिने आसारः वृष्टिः अभवत्, रविः शस्यं वृष्टौ प्रावहत्। अलसः रविः आत्मानं मुषितं मत्वा नष्टं शस्यं पश्यन् शिरः धृत्वा तत्र एव अतिष्ठत्। सत्यमेव उक्तम्, उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः।